వెల్కమ్ టు ఈపీజీ పాఠశాల। ఈపీజీ పాఠశాलायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं एसटीके श्रीरंगाचार्युलु आंध्रदेशे राजमहेन्द्रवरनगरे संस्कृतकलाशालायां प्राचार्यपदवीं निरूक्ष्य इदानीं निवृत्तोऽस्मि। अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य भट्टोजीदीक्षितस्य वैयाकरणमतोन्मज्जननामिका कारिकाग्रन्थस्य व्याख्यानभूते कौण्डभट्टविरचिते भूषणसारे मुख्यान् अंशान् वृत्तिस्वरूपमुद्दिश्य प्रस्तौमि। वृत्तिर्नाम व्यापारः। शब्दशास्त्रे शब्दस्य प्राधान्यात् वृत्तिशब्देन शब्दनिष्ठव्यापारस्य ग्रहणम्। तत्रापि दैविध्यं वर्तते। एका जहत्स्वार्धावृत्तिरिति, अपरा अजहत्स्वार्धावृत्तिरिति। यत्र समासघटकपदानाम् अर्धस्य त्यागः तत्र जहत्सार्धावृत्तिरिति, घटकपदार्थानां न त्यागः सा जहत्स्वार्धावृत्तिरिति स्थूलतः अभिप्रायः। तत्सर्वं विशदीकरोमि। अनन्तरं जहत्स्वार्थः अजहत्स्वार्थः चेति वृत्तिद्वयबोधकं सूत्रं, वृत्ति उपपादकं सूत्रं समर्थपदविधिः। तत्र सामर्थ्यन्नाम भेदसंसर्गौ इति लक्षणं कथितं। तत्र भेदस्य अर्थः कः, संसर्गस्य अर्थः कः, उभयोरपि अर्थः कः इति अंशः। एवं समर्थपदविधिः इत्यत्र पदद्वयं वर्तते। पदविधिशब्दार्थः कः, समासः इत्यादिकम्। एवं एकार्धीभावसामर्थ्यं कुत्र वर्तते, समासे एकार्धीभावः, वाक्ये व्यपेक्षा इत्येवं विभागः वर्तते। तादृश विभागे विशेषः वैलक्षण्यञ्च अद्य प्रस्तौमि। प्रथमतः वृत्तौ द्वैविध्यं। का नाम वृत्तिः? वृत्तिर्नाम व्यापारः। लोकेपि वृत्तिशब्दः व्यापारार्थक एव, परन्तु शब्दशास्त्रे शब्दस्य प्राधान्यमिति शब्दनिष्ठव्यापार एव अत्र वृत्तिशब्देन गृह्यते। सा च वृत्तिः जहत्स्वार्थावृत्तिः अजहत्स्वार्थावृत्तिरिति। वृत्तौ दैविध्यं शास्त्रे प्रतिपादिता। जहत्स्वार्थः नाम जहतु स्वं पदं यं सः जहत्स्वः। जहत्स्वः अर्थः यस्यां सा जहत्स्वार्था। सा च वृत्तिः जहत्स्वार्थावृत्तिः। बहुव्रीहि गर्भः
बहुव्रीहिः अत्र राजदन्तादिषु स्वशब्दस्य पाठात् परनिपातः जहत्स्वः जहत् स्वं पदं यं सः जहत्स्वः इत्यत्र स्वशब्दस्य राजदन्तादिषु पाठात् तस्य परनिपातः तद्भिन्ना अजहत्स्वार्था जहति पदानि स्वार्थं यस्यां सा जहत्स्वार्था इति कौण्डभट्टस्य वाक्यं केवल तात्पर्यबोधकमेव एवमस्ति ते समर्थसूत्रे भाष्ये अथ ये वृत्तिं वर्तयन्ति किन्ते आहुः इति प्रश्नः कृतः भगवता ये एकार्थीभाववादिनः विपेक्षावादिनो वा वृत्तिं कृत्यर्थित समास एकशेष सनाद्यन्त धातुरूपां वृत्तिं पदविधित्वात्तु सूत्रे सामर्थ्यवर्तेन वर्तयन्ति वर्णयन्ति इत्यर्थः किन्ते वृत्तिलक्षणम् आहुः इति ये वृत्तिं वर्तयन्ति इति प्रश्नस्य तात्पर्यम् अनन्तरं तस्य समाधानमुक्तं भगवता परार्थाभिधानं वृत्तिः इति तल्लक्षणं कथितं तत्र परार्थाभिधानं नाम परार्थान्वितस्वार्थाभिधायकत्वं परार्थतात्पर्यग्राहकत्वं च इति उभयधा अर्थः उपवर्णितः भाष्यकारेण एवं शास्त्रे वृत्तौ पक्षद्वयं प्रतिपादितं यथा पुष्पाणाम् अभावेपि गन्धान्वयमात्रेण इदानीं पुष्पाणाम् अभावेपि गन्धान्वयमात्रेण पूर्वतिनीं पुष्पसत्ताम् अनुमाय एवं वदन्ति खलु अयं मल्लिकापटः अयं चम्पकपटः इति तथा ज्ञायते तथा व्यवहारः लोके प्रसिद्ध एव एवमेव वृत्तौ पदानाम् इदानीम् अर्थाभावेपि नाम वृत्तौ समासे अर्थाभावेपि वाक्यदृष्ट सार्थक पदवर्ण आनुपूर्वी सत्ता मात्रेण यथा राज्यपुरुषः इति वाक्ये राजसंबंधवत् पुरुषप्रतीतिः तथा राजपुरुष इति वृत्तावपि तस्यैव प्रतीतिः नाम राजसंबंधवान् पुरुषः इत्येवं प्रतीतिः प्रतीतिभेदो नास्ति एवं उभयोरपि समासघटकपदयोः आनर्धक्यमेव दृष्टान्तबलात् प्रतीयते तत्र समासे तु विशिष्टशक्तिरेव हेतुः अवयवशक्तिमजानतामपि बालकादीनां समुदायशक्त्यैव बोधस्य सर्वानुभवसिद्धत्वेन अवश्यकल्पनीया समुदायशक्त्यैव राजविशिष्टपुरुषभारसंभवेन अवयवयोः राजपुरुषपदयोरपि तदर्थबोधकत्वं सिद्ध्यत्येव वाक्ये तु सर्वाणि पदानि अर्थवन्त्येव वृत्तौ समुदायशक्तिस्वीकारात् समासस्य अर्थवत्वेन प्रातिपदिकसंज्ञा सिद्ध्यति समुदायशक्तिस्वीकारमन्तरा प्रातिपदिकसंज्ञा वक्तुं नैव शक्यते
జహదప్యసౌ నాత్యంతాయ జహాతి య పరార్థ విరోధి తంజహాతి ఇత్యాదిన మహాభాష్యే పక్షాంతర కథనేపి సమాసఘటకపదార్థయో సర్వదా ఆనర్ధక్యమితి పూర్వోక్తపక్షే ఏవ న్యాయ్యమస్తి భట్టోజీదీక్షితస్య ఆశయః. కిన్నామ సామర్థ్యం పృథగర్థానాం ఏకార్థీభావः సామర్థ్యం నామ పృథగర్థబోధకశబ్దానాం ఏకార్థబోధకత్వం సామర్థ్యం. క్వ పృథగర్థాని క్వ వా ఏకార్థాని ఇది సందేహే. వాక్యే పృథగర్థాని సమాసే ఏకార్థాని. ఏవం రీత్యా జహత్స్వార్థ చేతి పక్షాంతరం యథాభాష్యం విచార్య సిద్ధాంత బోధనాయ భట్టోజీదీక్షితేన ఏవముక్తం. జహత్స్వార్థే ద్వే వృత్తి తే పునస్త్రిధా భేదః సంసర్గః ఉభయం వా ఇతి వాచ్య వ్యవస్థితేః ఇత్యేవం. మహాభాష్ये సమర్థసూత్రే సమాసాదావపి వాక్యవత్ వ్యపేక్షైవ సామర్థ్యం ఇది తృతీయపక్షः ప్రదర్శితः. భాష్యోక్తపక్షత్రయే నిత్యశబ్దాభిప్రాయేణ ఆద్యపక్షः ప్రదర్శితः. కార్యశబ్దాభిప్రాయేణ ద్వితీయపక్షः ప్రదర్శితः. నిత్యశబ్దవాదే జహత్స్వార్థవిచారस्य అవకాశः एव नास्ति. तत्र शब्दानां नित्यतया स्वार्थत्यागाद्ययोगात् तृतीयपक्षः वाक्ये इव वृत्तावपि विपेक्षैव इति स्वतन्त्रपक्षः इत्येवं रीत्या प्रदीपव्याख्याने कैयटेन लिखितम्. अत्र तृतीयपक्षे भाष्यकारस्य नैर्भर्यं नास्ति इति द्योतना एव. द्वे वृत्ति पुनस्त्रिधा इति द्वे वृत्ति इति भट्टोजीदीक्षितेन कारिकायां लिखितम्. एवमेव पदमञ्जर्यां भरदत्तमहोदयेन राजपुरुषी इत्यादौ पदद्वयेनापि प्रत्येकं राजपुरुष उभयस्थापनाया वृत्तौ एकार्थीभावः आवश्यकः. वृत्तौ जहर्स्वार्धा तु नैव युक्ता तस्माद् एकार्थीभावः व्यपेक्षा अजहत्स्वार्था च इति त्रयं समुचितमिति च उक्तं. तदप्ययुक्तमेवेति दीक्षितानाम् आशयः. तदर्थमेव कारिकायां पुनः द्वे वृत्ति इति स्पष्टतया लिखितम्. तस्मात् एकार्थीभावः व्यपेक्षा च इति यत् पक्षद्वयं भाष्ये प्रथमतः उपन्यस्तं तदेव अभिप्रेत्य जहत्स्वार्धा विचारः कृतः. अत्र एवं विभागे एकार्थीभावः समासादौ व्यपेक्षा तु वाक्ये इत्येवं विभागः व्यवस्था. वृत्तौ समुदायशक्तिस्वीकारात् जहत्स्वार्थापक्षः न्यायः. परस्परान्वये योग्यतारूपसामर्थ्यं पदानां स्वार्थत्यागेन संभवति इति. व्यपेक्षा जहत्स्वार्था च एकैव. तस्मात् एकार्थीभावः जहत्स्वार्था च इति अनर्थान्तरम्.
విపేక్షా జహత్స్వార్థా చ ఇత్యనర్థాంతరం. ఏమో సమరసూత్ర భాష్యస్థ నిష్కృష్ట పక్షద్వయ మధ్యే పూర్వపదార్థ ప్రధానో అవీభావ उत्तरपदार्थ प्रधानो तत्पुरुषः इत्यादि या व्यवस्था पूर्वैः वैयाकरणैः प्रदर्शितः सा च व्यवस्था प्रायोवादी एव. समासान्तर्गतराजादिपदानां समासात् पूर्वं वाक्ये अर्थवत्वं तेषामेव समासघटकदशायाम् अनर्थकत्वमिति तस्य तात्पर्यम्. इतः वृषभयावक शब्दादिषु पदेषु वृषादिपदानामिव तत्र केवल वृषशब्दस्य शक्तदावच्छेदक आनुपूर्वी सत्वात् तु अर्थवत्वं. वृषभशब्दघटकदशायां तु तदानुपूर्व्याः अभावात् अनर्थकत्वं आनुपूर्व्यन्तरघटकत्वाभाव विशिष्ट आनुपूर्व्याय एव शक्ततावच्छेदकत्वात्. एवं प्रकृतेपि यथा एकस्यैव मणेः सिद्धेश्च उत्तेजक औषधि शिशादेशादशायां न दाहानवधिप्रतिबन्धकत्वं तदभावदशायां तु तत्प्रतिबन्धकत्वं यथा तद्वदेव. अस्मिन् पक्षे संगतार्थः समर्थः संसृष्टार्थः समर्थः. यथा संगतं घृतं संगतं तैलम् इत्युच्यते तत्र एकीभूतम् इत्यर्थः. एवं संसृष्टः अग्निः इत्यनेन एकीभूतमिति गम्यते. संगतसंसृष्टशब्दौ पर्यायो परस्पर संसृष्टार्थोपस्थितिरेव जहत्स्वार्थावृत्तिः न तत्र पृथगोपस्थितिः. एकार्थीभाव सामर्थ्य बलात् समुदाये विशिष्टिबोधनाच्च अतः समुदाये एव विशिष्टार्थबोधकत्वं वर्तते. अवयवास्तु अर्थरहिता एव अतएव जहत्स्वार्थात् तत्रैव यत्र रूढिर्विरोधिनी इति वृद्धैरुक्तं. यत्र तु समुदायशक्तिः अवयवार्थविरोधिनी तत्र जहत्स्वार्थावृत्तिराश्रीयते इति तदर्थः. न जहति पदानि स्वार्थं यस्यांसा अजहत्स्वार्था. राजपुरुषादि समासादौ न अतिरिक्ता शक्तिः विपेक्षारोपसामर्थ्यमपि समर्थसूत्रेणैव बोधितमिति. अथ यद्येवम् एकार्थीभावसामर्थ्यम् अथापि विपेक्षासामर्थ्यं किं कथमेतत् ईतासूत्रेण आहोस्यतु अन्यतरस्मिन् पक्षे भूयः सूत्रं कर्तव्यम् इत्येवं रीत्या शङ्कासमाधानपरभाष्येण पक्षद्वयमपि समर्थसिद्धेनैव बोध्यते इति स्पष्टम् अवगम्यते. परस्परान्वये योग्यतारूपव्यपेक्षा सामर्थ्यं पदानां स्वार्थत्यागे न सम्भवति इति. व्यपेक्षा अजहत्स्वार्था च इत्येकैव. एवञ्च एकार्थीभावः जहत्स्वार्था च इति न अर्थान्तरम्. तथैव व्यपेक्षा अजहत्स्वार्था च इत्य अनर्थान्तरम् इति भट्टोजीदीक्षितानाम् आशयः. तस्मात् राजपुरुषादिसमासादौ न अतिरिक्ता शक्तिः कल्पकाभावात् क्लुप्तराजादिपदादेः अर्थोपस्थिति संभवे तत्कल्पनस्य गौरवपराहतत्वात्. वृत्तेः प्राक् वाक्ये क्लुप्ता या पदशक्तिः तत्यागे प्रमाणञ्च नास्ति. तथा अक्लुप्तसमुदायशक्तिस्वीकारस्य ग्रहणेपि
मानौ नास्ति च तथा च आकांक्षादिवशात् क्लृप्तशक्त्येव विशिष्टार्थबोधः। राजपुरुष इत्यादौ परस्परसाकांक्षयोः राजपुरुषयोः सम्बन्धस्य राजादिपदोत्तर विभक्तिः वाचका। राजपुरुषादि वृत्तौ तु अवयवशक्त्योपस्थितयोः राजपुरुषयोः परस्परसाकांक्षयोः सम्बन्धः राजासुन्दरी इत्यादौ विशेषविशेषणभाववत् समुदायशक्यः। परन्तु न विशिष्टशक्त्येकोपस्थितिनियामकः। उपस्थितयोरर्थयोः आकांक्षानन्तरमेव तत्प्रतीति जहत्स्वार्थापक्षाद्वैलक्षण्यौ अजहत्स्वार्थापक्षे। अजहत्स्वार्थापक्षे परस्पर संसृष्टार्थोपस्थितिरेव न पृथगोपस्थितिः। अजहत्स्वार्थापक्षे उपस्थितयोः अवयवार्थयोः संसर्गः इदं शक्तौ इत्याकारकः शक्तिग्रहः। सम्बन्धस्य समुदायशक्तित्वादेव तस्य प्रातिपदिकत्वसिद्धिः। अयमेव जहत्स्वार्थापक्षः भाष्ये विपेक्षारोपतया भगवता पतञ्जलिना प्रदर्शितः। तत्र हि भाष्ये सम्प्रेक्षितार्थः समर्थः, सम्बद्धार्थः समर्थः, कपोदरः सम्बध्राति व्यतिशङ्क इत्यर्थः, सम्बद्ध इत्युच्यते। यो रज्ज्वा अयसा वा कीलेन वा व्यतिषिक्तो भवति तत्र सम्बद्धः इति व्यवहारः दृश्यते। नावश्यं बध्नाति हि व्यतिशङ्क एव वर्तते, किं तर्हि आहारावपि वर्तते। तद्यथा सम्बद्धौ इमौ दम्यौ इति लोके उच्यते। यौ अन्योन्यं न जिहीतः इति तात्पर्यम् इत्यर्थः। अथवा भवति च एवं जातीयकेषु बध्नाति इति पदप्रयोगः। तद्यथा अस्तुनो गर्गैः सम्बन्धः, एवं अस्तुनो वत्सैः सम्बन्धः इत्येव। का नाम हानिः इति चेत् परस्परं विना शाब्दबोधजनकत्वम्। एवं स्थिते अस्याम् अजहत्स्वार्थायां पदार्थयोः पृथगोपस्थित्यनन्तरमेव आकाङ्क्षावश्येन विशिष्टबोधोत्पत्त्या विशिष्टबोध अविदूर प्राक्षणस्थित पदार्थोपस्थितिमादाय विशेषणान्वयापत्तिः इत्येवं दोषवारणा एव सविशेषणानावृत्तिनावृत्तसविशेषणयोगः इत्यादिना वार्तिकारेण न हि राजपुरुषः सुन्दरः इत्यत्रापि समासो न भवति इति शङ्कितुम् अवकाशः। यतो हि उपवितं व्याघ्रादभिः सामान्याप्रयोगे इति सूत्रे सामान्याप्रयोगे ई पदनिवेशेन वृत्तिर्भवत्येव तत्र। क्वचित् चेत् प्रधानस्य सापेक्षस्यापि समासः इत्येवं तेनैव ज्ञाप्यते। सामान्याप्रयोगे इत्यनेन ज्ञाप्यते। उपात्त विशेषण विजातीय विशेषयोगः प्रधानस्य युक्तमेव इत्येवं विषयः सामान्याप्रयोगे इति पदेन ज्ञाप्यते। समर्थपदविधिः किं नाम सामर्थ्यं?
अत्र पक्षत्रयम् उपन्यस्तं महाभाष्यकारेण तदनुसृत्यैव दीक्षितेनापि भेदः संसर्गो वा उभयम् इति भेदः संसर्गः उभयं वा इति वाच्यव्यवस्थितेः इति दीक्षितकौण्डभट्ट प्रभृतिभिः उक्तम्। भेदः सामर्थ्यम् इत्येकः पक्षः, संसर्गः सामर्थ्यम् इति द्वितीयः पक्षः, भेदसंसर्गौ उभौ सामर्थ्यम् इति तृतीयः पक्षः। तत्र प्रमाणं सामर्थ्यं नाम भेदः संसर्गो वा अपराः भेदसंसर्गो सामर्थ्यमिति इति समर्थसूत्रस्थभाष्यमेव प्रमाणम्। यदि च वृत्तौ भेदसंसर्गो न स्यातां तदा सामर्थ्यमेव न स्यात्। अत एव समर्थाधिकारोऽयं वृत्तौ क्रियते इति महाभाष्ये उक्तम्। इदञ्च कप्पुनर्भेदः संसर्गो वा यः राज्ञः इत्युक्ते सर्वं स्वं प्रसक्तं, पुरुषयुक्ते सर्वः स्वामी प्रसक्तः इत्यादिना स्पष्टीकृतं भगवता भाष्यकारेण। इहेदानीं राजपुरुषमानया इत्युक्ते राजा पुरुषं निवर्तयति अन्येभ्यः स्वामिभ्यः, पुरुषोऽपि राजानम् अन्येभ्यः स्वेभ्यः व्यावर्तयति। एवं उभयस्मिन् उभयतः व्यवच्छिन्नम्। अतः भेदवदर्थोपस्थापकत्वं सामर्थ्यम् इति तस्य तात्पर्यम्। तत्र भेदः अन्योन्याभावः। भेदस्य वाच्यत्वे राजपुरुषे इति समस्तपदात् अराजकीयभिन्नः इति बोधः। राजा पुरुषं निवर्तयति अन्येभ्यः स्वामिभ्यः। राज्ञः अयं पुरुषः मम पुरुषः इत्यभिप्रैति। पुरुषशब्दः राजानम् अन्येभ्यः स्वामिभ्यः निवर्तयति। अयं मम राजा न तु अन्यस्य राजा इत्येवं रूपेण। अस्य भेदस्य अवाच्यत्वे राजपुरुषसुन्दरः इति वतु राजपुरुषो देवदत्तस्य इत्यादि प्रयोगापत्तिः। वाच्यत्वे तु पुरुषे राजभिन्नसम्बन्धित्वसत्त्वात् न प्रयोगापत्तिः। उच्युपस्थाप्य राजसंबंध व्यक्तिगत राजसंबंधः राजवर्णस्वामिक भेदव्याप्यतया अनुमीयते। तत्र संसर्ग एव सामर्थ्यमिति पक्षे द्वितीयपक्षे संसर्गः इति द्वितीयपक्षः। तस्मिन् पक्षे राजसंबन्धवान् इत्येव शब्दतया भासते। स्वत्वसमानाधिकरणः राजवर्णस्वामिकभेदः संसर्गव्याप्यतया अनुमीयते। अनन्तरं भेदसंसर्गो सामर्थ्यमिति तृतीयपक्षः। न केवलं भेदः नापि संसर्गः, उभावपि सामर्थ्यशब्देन उच्यते वाच्यो। तदा राजकीयभिन्नः राजसम्बन्धश्च अयं पुरुषः इति स्याद्बोधः। एवम् औपगवः इत्यत्र अनुपगवापत्यभिन्नः तदपत्यञ्च इति बोधः। एवञ्च भेदसंसर्गप्रकारकबोधोदयात् भेदसंसर्गो सामर्थ्यम् इति तृतीयपक्षः। एवं वृत्तौ एकार्थीभावः विपेक्षा इत्युभौ सूत्राक्षरमर्यादया समर्थसूत्रात् बोधितो। तयोर्मध्ये एकार्थीभावपक्षे एव भवतः भाष्यकारस्य नैर्भर्यम् अस्ति इति कृत्वा स एव सिद्धान्तपक्षः। यतो हि अधेय तस्मिन् व्यपेक्षायां सामर्थ्ये यो सावेकार्थीभाववृत्तो विशेषः स वक्तव्यः।
ఇది విపేక్షాపక్షదూషణపరभाष्यं ప్రమాణం భవతిమర్హతి. వృత్తౌ ఏకార్థీభావ అనభ్యుపగమే వాక్యే ఇవ వృత్తావపి ఉపసర్జనపదార్థే విశేషణాన్వయాదీనాం ప్రసంగాత్ తద్యావృత్తి వచనైనైవ కర్తవ్య. ఏకార్థీభావ సవిశేషణయోగోన సవిశేషణానా వృత్తినా వృత్త సవిశేషణయోగోన ఇత్యవన్రీత్యా ఏకార్థీభావపక్షే తు న కించిద్ వచనేన ప్రతిపాదితవ్యం. ఏవంచ తత్తద్వచనకరణరూపగౌరవగ్రస్తత్వాత్తు వృత్తౌ యపేక్షాపక్షః నాశ్రణీయః ఇది భగవతః పతంజలేః ఆశయः. అనంతరం పదవిధి శబ్దార్థः. పదస్య విధిః ఇది షష్ఠీ సమాసः. విపూర్వాధ్యాయः విధానం విధిరితి భావార్థే ఉపసర్గే గోక్కిః ఇది సూత్రేణ భావే కిప్రత్యయే కర్మణః తత్ర అనభిధానాత్తు కర్మణి కిప్రత్యయే కర్తృకర్మణోకృతి ఇది కర్మషష్ఠ్యంతేన సమాసः. తేన పదానాం అసతాం నిష్పాదనం పదవిధి ఇత్యర్థలాభేన సమాసాత్ తద్ధిత శుబ్ధాతు వృత్తయః న సంగృహ్యరన్. తత్ర హి పదానాం సతాం సమాసాది కార్యం విధీయతే నతు పదత్వం. తస్మాత్ పదవిధిరిత్యత్ర కర్మణ్యేవ కిప్రత్యయః కార్యః. తథా చ పదముద్దిశ్య యో విధి స సమర్థాశ్రితో హోతి ఇతి సమర్థపదవిధిరితి సూత్రస్య అర్థః సిద్ధ్యతి. సామర్థ్యంచ పృథగర్థానామేకోపస్థితి రూప ఏకార్థీభావः. ఏవం సిద్ధాంతపక్షరీత్యా పూర్వపదార్థప్రధానో అవయీభావः ఉత్తరపదార్థప్రధానో తత్పురుషः ఉభయపదార్థప్రధానः ద్వంద్వः ఇత్యాది సమాస విభాగः నోపపద్యతే एव. किन्तु रेखागवयन्यायेन उत्सर्गोऽपि परम्पर एव बोधकः इति वामनहरदत्तादि प्राचीनवैयाकरणैः प्रतिपादितोऽयं विभागः इत्यवगम्यते. समासे एकार्थीभावस्वरूपं समासे तावत् एकार्थीभावस्वरूपं किम्? लोके राजपुरुषः कृष्णस्यतः चित्रगुः इत्यादि सिद्धप्रयोगाः प्रसिद्धाः. अत्र विवक्षितार्थानुसारेण प्रातिपदिकेभ्यः सुपः प्रवर्तन्ते. राजसम्बन्धविशिष्टपुरुषं बोधयितुं राजन् पुरुष इति प्रातिपदिकाभ्यां सुपौ प्रवर्तेते. राजन्गस् पुरुषासु इति तत्स्वरूपो. अयम् अलौकिकविग्रहः लोके प्रयोग अनर्हस्य लोकप्रयोगार्ह पदघटित समुदायवत्वं लौकिकविग्रहत्वं. यथा राज्ञः पुरुषः कृष्णोश्रितः पेतुम् अम्बरमयस्य इत्यादि रूपं. लोकप्रयोगार्ह पदघटित समुदायवत्वं लौकिकविग्रहवत्वम्. अलौकिकविग्रहावस्थायां समाससंज्ञा प्रवृत्त्यर्थम् एकार्थीभावकल्पना अवश्यं कार्या. अयमेव एकार्थीभावः पदशक्तिरूपः वाक्यस्थपदशक्तेः समासस्थपदशक्तेः किञ्चिद्वैलक्षण्यसत्त्वे समासस्थपदशक्तेः एकार्थीभावव्यवहारः. एकार्थीभावोपपादिका च समुदायशक्तिः न तयोरैक्यम्. एषा च समुदायशक्तिः राजर्गस् पुरुषासु इति अलौकिकविग्रहावस्थायां
समुदायस्य राज्यसम्बन्धो पुरुषे शक्तिविग्रहो जायते इति प्राथमिकावस्था तत्रैव कल्प्यते। एतन्मूलकतया एव अस्यामेव अलौकिकविग्रहावस्थायाम् एकार्धीभावस्य आरोपः इति तु द्वितीयावस्था। अनन्तरं समर्थयोः पदद्वयोः समाससंज्ञा प्रवृत्तिरिति तृतीया अवस्था। प्राथमिकावस्थायां समुदायस्य विशिष्टार्थे शक्तिस्वीकारात् राजन्यस्पुरुषासु इति समासरूपसमुदायस्य अर्थवत्वेन तन्निबन्धनप्रातिपदिकसंज्ञां प्रवर्तते इति चतुर्थावस्था। एतावत्पर्यन्तम् अर्थपरिणाम एव न तु शब्दपरिणामः। अनन्तरं पञ्चमावस्थायां तु प्रातिपदिक अवयवसुपः सुबोधादिप्रातिपदिको सूत्रेण लुक् प्रवर्तते। तदा राजन् पुरुष इति भवति सुब्रुकनन्तरम्। अनन्तरम् उपसर्जनस्य पूर्वनिपातः इति षष्ठावस्था। अनन्तरं विशिष्टात् सुबुत्पत्तिः इति सप्तमी अवस्था। एवं रीत्या अनेक अवस्थाभेदेन राजपुरुषादिरूपसिद्धिः। अत्र एकार्धीभावोपपादक समुदायशक्तिस्वीकारे समर्थपदविधिः इति भगवतः पाणिनेराचार्यस्य सूत्रमेव प्रमाणम्। एवञ्च लौकिकविग्रहादेव राजपुरुषादिसमाससिद्धिः न तु राज्ञः पुरुषः इति लौकिकविग्रहात्। पुनः वच्मि एवञ्च अलौकिकविग्रहादेव राजपुरुषादिसमाससिद्धिः न तु राज्यपुरुषः इति लौकिकविग्रहात्। राजपुरुष इति समासघटकपदानाम् अर्थबोधकं वाक्यं विभाषा इति महाविभाषाधिकारे विहितानां तत्पुरुष बहुव्रीहि द्वन्द्वादिसमासेषु वृत्तेः नाम एकार्धीभावस्य विधानात् तादृशसमासः अनित्यः। अनित्यपक्षे व्यपेक्ष्य वा। एवञ्च एकार्धीभावे समुदाये विशिष्टशक्त्या राजपुरुषे समस्तरूपं वृत्तेः वैकल्पिकत्वे विपेक्षायां राज्यपुरुष इति व्यस्तरूपञ्च लोकप्रसिद्धस्य प्रामाणिकतया एवं व्यवस्था सिद्ध्यति।